किं शब्दस्य रूपाणि त्रिषु लिङ्गेषु? किं शब्दरूप पुंलिङ्गं। प्रथमा विभक्ति कः कौ के द्वितीया कं कौ कान् तृतीया तेन काभ्यां कैः चतुर्थी कस्मै काभ्यां केभ्यः पंचमी कस्मात् काभ्यां केभ्यः षष्ठी विभक्ति कस्य कयोः केषां सप्तमी कस्मिन् कयोः केषु। किं शब्दरूप पुंलिङ्ग। किं शब्दरूप स्त्रीलिङ्ग। प्रथमा विभक्ति का के काः द्वितीया कां के काः तृतीया कया काभ्यां काभिः कस्यै काभ्यां काभ्यः पंचमी कस्याः काभ्यां काभ्यः षष्ठी कस्याः कयोः कासां सप्तमी कस्यां कयोः कासु। किं शब्दरूप नपुंसकलिङ्ग। प्रथमा विभक्ति किं के कानि द्वितीया किं के कानि तृतीया केन काभ्यां कैः चतुर्थी विभक्ति कस्मै काभ्यां केभ्यः पंचमी कस्मात् काभ्यां केभ्यः षष्ठी कस्य कयोः केषां सप्तमी कस्मिन् कयोः केषु। किं शब्दरूप नपुंसकलिङ्ग।